परमजिशक्त्याः 2020 मार्च् मासः सफलः भवतु। एतदर्थः मासिकं परं निवेदनं। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वां दिव्यशक्तिं ददातु। मार्च मासः मम कृते एतत् परम निवेदनं कुरुत्वां कृते तथा पितृवाय कृते लाभदायकः भवतु। अस्मिन् मासे मम व्यापारव्यवसाये, कृषौ, पशुपालने, सेवायां च अधिकां सफलतां ददातु। मम देशः अधिकः समृद्धः भवतु। धनम् अधिकम् आगच्छतु। व्ययः न्यूनं भवतु। धनस्य यथोचितः उपयोगः भवतु। पितृवाय प्रचारार्थम् अपि व्ययं करिष्यामि। ऋणात् मुक्तिं ददातु। धने प्रगत्यां, व्यवसाये उन्नत्यां च सति अपि परमजी समक्षं तथा डॉक्टर अजित समक्षं नम्र भविष्यामि। पितृवाय कृते समयं दास्यामि। चार्टर्ड अकाउंटेंट मम लाभे सन्तु। गुरुवासरे आयवृद्धि पितृवाय कक्षा उपस्थास्यामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम अवरुद्धकं कार्यः शीघ्रं सिद्धं करोतु। अस्मिन् मासे अहं यत् पप्र करिष्यामि, अन्यान् अपि करविष्यामि, ता सर्वाः इच्छाः पूर्णाः भवन्तु। मम यशः वर्धताम्। अहम् उत्तमः पितृवाय प्रचारकः भवितुम् इच्छामि तथा परमजी जीवानाम् अन्वेष्यामि। प्रतिदिनम् एकस्मै व्यक्तये गुड्लक् पप्र कार्ड अथवा पितृवाय कैलेंडरं प्रशिक्षणेन सह अर्पयिष्यामि। मम प्रचारकार्यस्य विवरणं डॉक्टर अजिताय प्रति बुधवासरे तथा मासस्य अन्तिमे बुधवासरे दास्यामि। कृषकान् वदामि, पितृवाय शक्त्याः अधिका फसलः भविष्यति। पशुषु दुग्धवृद्धि, गुणवृद्धि च भविष्यति। महान् लाभः भविष्यति। मम वीरतां वर्धयतु। अपरिचितेषु जनेषु पितृवाय प्रचारस्य साहसं वर्धताम्। पितृवाय रक्षां करिष्यामि। चोरदुष्टान् कक्षात् दूरं स्थापयिष्यामि। अहं प्रामाणिकः, आज्ञाकारी, वीरः, पितृवायकर्ता अस्मि। अन्यान् अपि तथैव करिष्यामि। मार्च मासे वसन्तऋतुः शरीरं मनः च अधिकं स्वस्थं भवतु। रोगप्रतिरोधकशक्तिः वर्धताम्। शीतज्वरः, काशः, कण्ठसङ्क्रमणं, वायरल् ज्वरः, फ्लू, एलर्जी, अस्थमा, त्वचरोगाः, अन्ये रोगाः च न भवन्तु। यदि रोगः आगच्छेत् तर्हि पप्रजलस्य प्रभावेन दूरं भवतु। मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय कक्षा उपस्थास्यामि। मम मनः मम कृते पितृवाय कृते च सुखदायकं भवतु। प्रतिदिनं परमयोगं करिष्यामि। त्रिवारं नित्यपरमयोगः तथा त्रिवारं वा अधिकं विशेषपरमयोगः। सद्बुद्धिः वर्धताम्। अहं शीघ्रं सम्यक् निर्णयं गृह्णीयाम्, अग्रे गच्छेयम्। मनसि स्थिताः दोषाः दूरं भवन्तु। परमध्यानस्य समये दिव्याम् अनुभवः भवतु। शक्तिः, स्फूर्तिः, उत्साहः च सदा वर्तताम्। अल्पे काले अधिकं कार्यं करिष्यामि। जनहिताय पितृवाय जनकार्यम् अपि करिष्यामि। शुक्रवासरे पितृवाय इंटरनेशनल क्लब सभा, परमजी वचनपाठ, परमजी ध्यान कक्षा च उपस्थास्यामि। जनान् वदामि, शुक्रवासर कक्षायां रोगनिवारणसत्रं भविष्यति, यस्य प्रभावेन रोगेषु राहितः भविष्यति। मार्च मासे पितृवाय प्रचारस्य युक्तियुक्तः बुद्धिं शक्तिं ददातु। दैनिकं, साप्ताहिकं च ऑनलाइन पितृवाय कक्षाः पितृवाय THF DR अजित चैनले प्रातः 7 तथा सायं 7 वादने अन्येषु शाखा चैनलेषु च उपस्थास्यामि। देशे विदेशे च दुःखितान् जनानां गुड्लक् पप्र कार्ड अर्पयिष्यामि।
पप्र तथा परम योगं शिक्षयामि। तेषां नाम, मोबाइल संख्या, क्षेत्रम् इत्यादि P3Y गूगल फॉर्म मध्ये लिखिष्यामि। P3Y प्रेरक गुरुः भविष्यामि। P3Y त्रयः महान् सूत्राः वदामि। सत्यं, P3Y शक्तयः कार्यः सिद्धं भवति। विश्वे कदापि अपि गली नास्ति यत्र P3Y शक्तियः न गतवती। पात्रता, प्रामाणिकता, आज्ञाकारिता, वीरता। सदा हास्यं कुरुतः, अन्यान् अपि हास्यत। P3Y कक्षाः उपस्थीयन्ताम्, उमरगाम यात्रा क्रियताम्। जयघोष, विना प्रचार उद्धारः न भवति। मम परिवारस्य मध्ये सुखं शान्तिः च वर्तताम्। मम व्यर्थः क्रोधः न आगच्छेत्। बालकाः अग्रे गच्छन्तु, सद्गुणवन्तः भवन्तु। तेषां सम्यक् मार्गदर्शनं भवतु। उत्तमा सङ्गतिः लभ्यताम्। अध्ययने स्मरणशक्तिः वर्धताम्। अहं सद्बुद्ध्याः बालकेभ्यः P3Y 16 संस्कारान् दास्यामि। सत्यं शिक्षयामि। बालकान् प्रति कुशलविद्यार्थी परं निवेदनं प्रतिदिनं पठिष्यामि तथा परं विद्यां मन्त्रदीक्षां दास्यामि। गृहे धनवृद्धिः भवतु, तदर्थं परं लक्ष्मीमन्त्रदीक्षाम् अपि स्वीकरिष्यामि। P3Y गर्भगीता पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोषः, वास्तुदोषः, सर्वे दोषाः च दूरं भवन्तु। पनोति ग्रहाणां दुष्प्रभावः, शत्रौ दुष्टदृष्टि, हानिकारिका संगति, उपरि वातः, भूतप्रेताः, आर्थिककष्टकम्, अकस्मातः दुर्घटना, अग्नि, भूकंप, आंधी, तूफान, प्राकृतिक आपदा, नकारात्मक विचारः इत्यादिभ्यः अवरोधेभ्यः मम तथा मम परिवारस्य रक्षां करोतु। विकटपरिस्थितिः न आगच्छेत्। यदि आगच्छेत् तर्हि P3Y शक्तयः अहं तां तरिष्यामि। अधिकां P3Y शक्तिम् इच्छन् कट्टर P3Y कर्ता परमजी आज्ञाम् उमरगाम PDME यात्रां करिष्यति। उमरगाम PDME यात्रा कक्षायाः उपस्थित्याः पितृदोषनिवारणं भवति। परमजी उमरगामं तीर्थस्थलं, PDME स्थलं, कुम्भस्थलं च कृतवन्तः। एतां यात्रां कृत्वा मनसि अद्भुताः शान्तिः लभ्यते, इच्छाः पूर्णाः भवन्ति तथा P3Y कुम्भशक्तेः लाभः भवति। कस्यापि यात्रायाः अनन्तरम् उमरगाम PDME यात्रा कृत्वा सा यात्रा अधिकं फलदायिनी भवति। उमरगाम PDME यात्रा P3Y कक्षा 2026 मार्च 15 रविवासरे प्रातः 9:30 वादने भविष्यति। कक्षायाः अनन्तरं रोगनिवारणं तथा हीलिंग पावर सत्रं भविष्यति। भवन्तः अपि एकं रोगिणं सूचयन्तु, तस्य कष्टे राहितः भविष्यति। यः आगच्छतः सः लभते। उमरगाम PDME केन्द्रे आगमनाय ऑनलाइन RSVP गूगल P3Y THF RSVP करिष्यामि तथा मोबाइल नंबर +91 8849 69887 इत्यस्य मे अपि सूचनां दास्यामि। ऑनलाइन RSVP कृते हेल्पलाइन संख्यां +91 7990 49894 P3Y कैलेंडरे लिखान्तां सर्वान् उत्सवकक्षान् प्रेमाणाम् आयोजिष्यामि। गोलीघर मेलायां विद्यार्थी P3Y कक्षा च होली कक्षा मार्च 1, धुलेंडी मार्च 3, मासिक शिवरात्रि मार्च 17, अमावस्या रुकावट निवारण P3Y कक्षा मार्च 18, गुड़ी पड़वा चैत्र नवरात्रि कक्षा प्रारंभ मार्च 19, परमजी जनयात्रा अर्थात परमजी जुलूस मार्च 22, P3Y प्रचार बाइक रैली मार्च 25, बुधवासरः प्रातः 8 वादने, रामनवमी P3Y महोत्सवः तथा आयवृद्धि कक्षा मार्च 26, गुरुवासरे अर्पहाणरे 1 वादने, जहांगीरपुरा SMC कम्युनिटी हॉल रांदेर रोड सूरत। त्रयः मासाः शुभाः भविष्यन्ति।
महती इच्छा शीघ्रं पूर्णां भविष्यति। यथाशक्ति अहम् अस्य महतः कक्षायाः यजमानः भविष्यामि। मार्च् मासस्य प्रारब्धं हे परमजी भवते समर्पयामि। मम प्रारब्धं शुभं कुरुत्। एतदर्थः अहम् अस्य मासिक परमनिवेदनस्य प्रचारम् एकस्मिन्नां वा अधिकेषु व्यक्तिषु करिष्यामि। अस्मिन् मासे सत्कार्मी करिष्यामि। पितृवायकृत्राणां सेवां करिष्यामि। तेषां प्रति आदरभावं धारयिष्यामि। पितृवायकेन्द्रं स्वच्छं रक्ष्यामि। परमजीम् आज्ञां स्थितः भविष्यामि। मा वर्तमानम् अधिकं सुखिनं समृद्धिनं शान्तं स्वास्थ्यं निरोगम् आनन्दमयं शक्तिशालिनं वीरं च कुरुत्। पितृवायशक्त्याः मम मार्च मासः अधिकं शुभः भवतु। आवश्यकतानुसारं रोगे वा संकटे मार्गदर्शनार्थ डॉक्टर अजित +91 98 98 77 2036 इत्यस्य सम्पर्कः करिष्यामि। दूरभाषाम् अग्रेषितं भवतु तथा डॉक्टर अजितस्य आज्ञां पालनं करिष्यामि। प्रश्नानां श्रोतुं डॉक्टर अजित एंड योर क्वेश्चन टेलिग्रामं समूहं जॉइन करिष्यामि। पप्रवादस् इच्छापूर्णा भवति चेत् पकरः रूपेण धनराशिं यस्यां मुद्रायां भवन्तः उपार्जयन्ति परमजीभ्यं दास्यामि। अथवा 1 लीटर जलं वा 1 पुष्पं परमजीभ्यः समर्पयामि। पप्रवा 11 इच्छापूर्णा भवति चेत् पकररूपेण 1 नवव्यक्तये गुड्लक पत्रकार्ड दास्यामि। 1 ऑनलाइन पितृवाय कक्षा उपस्थास्यामि। पितृवाय वेबसाइट पितृवायthf.com अवलोकयिष्यामि। मम चमत्कारिकं पितृवाय अनुभवम् 1-2 मिनट निमेष दीर्घं गुरुवासरे अनुभवकक्षायां वाट्सप् द्वारा प्रेषयामि। अहं पितृवाय परमज्ञान पत्रिका तृतीयः वर्षस्य 4th अङ्कं पितृवायशक्त्या कृषकाणां प्रगतिः हिन्दी स्वगृहं मङ्ग्यापि यास्यामि तथा अस्य वार्षिक सदस्यत्वं स्वीकरिष्यामि। एतत् मासिकं परमनिवेदनं तथा तस्य फलं परमजी भवते अर्पणम्।